प्रिय भक्तों नमस्कार, जय माता दी, जय माँ आदि शक्ति। प्यारे भक्तों, नवरात्रा शुरू होने वाली है और जगह जगह अनुष्ठान और माता की आराधना की जाएगी। और हमारे शास्त्रों में विधान है और ऐसा माना जाता है कि नवरात्र के इन 9 दिनों में माता के विभिन्न रूपों की पूजा अर्चना की जाती है। और इन 9 दिनों में माता को जो भी प्रसन्न कर लेता है, माता उसके सारे दुख, परेशानी और संकट हर लेती है। प्यारे भक्तों, आप भी माँ को अपने घर बुलाना चाहते हैं और माँ का आशीर्वाद पाना चाहते हैं तो नवरात्रा में रोजाना इस गुप्त और दिव्य मंत्र को अवश्य सुनिएगा। आपके जीवन में खुशियां ही खुशियां होगी और माँ आदि शक्ति की कृपा आप पर हमेशा बनी रहेगी। आपको मनवांछित फल मिलेगा और जो भी मनोकामना आपके मन में है वो पूरी होगी। अगर आपको विश्वास नहीं है तो आज से ही रोजाना इस मंत्र को सुनना शुरू कर दीजिए। माता आदि शक्ति की कृपा आप पर हमेशा बनी रहेगी। प्यारे भक्तों, मंत्रों में असीम शक्ति होती है। इनके उच्चारण से आप जग को जीत सकते हैं। प्यारे मित्रों, ये मंत्र रोड़पति को करोड़पति भी बना सकते हैं और करोड़पति को रोड़पति भी बना सकते हैं। बस इसमें अंतर होता है मन में पूरी श्रद्धा और विश्वास की। अगर आपके मन में पूरा श्रद्धा और विश्वास है तो आपको वो सब हासिल होता है जो आपकी इच्छा होती है, क्योंकि ईश्वर कभी भी अपने भक्तों को निराश नहीं करते। प्यारे भक्तों, अगर आप मंत्रों का जाप विधि विधान से करते हैं या श्रद्धा भाव से सुनते हैं तो ही आपको उसका फल मिलता है और आपके जीवन में कभी कोई परेशानी संकट नहीं आता। तो प्यारे भक्तों, नवरात्रि में पूरे श्रद्धा विश्वास के साथ माता का ध्यान करते हुए इस मंत्र को रोजाना सुनना शुरू कर दीजिए। आपको सफलता अवश्य मिलेगी और माँ आदि शक्ति आपके दुखी जीवन में सुख ही सुख भर देगी। अरे भक्तों, ये मंत्र कोई साधारण मंत्र नहीं, ये दिव्य मंत्र है जो माता आदि शक्ति को बुलाने का सामर्थ्य रखता है। अगर आप भी अपने जीवन में सफलता प्राप्त करना चाहते हैं, अपने दुखों को दूर करना चाहते हैं और माता आदि शक्ति की कृपा प्राप्त करना चाहते हैं तो अपनी आंखों को बंद कीजिए और इस मंत्र का पूरा आनंद लीजिए। फिर देखिए आपके जीवन में कैसे कैसे चमत्कार आपको देखने को मिलेंगे। तो आइए जानते हैं कौन सा भी मंत्र। इससे पहले आप भी वीडियो पे पहली बार आए हैं तो वीडियो को लाइक करके चैनल को सब्सक्राइब कर दें और कमेंट में जय माता दी लिखकर अपनी हाजिरी अवश्य लगाएं। मंत्र कुछ इस प्रकार है। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली। भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। नमस्तस्ये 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 नमो नमः। नमस्तस्ये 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 नमो नमः।